ज्ञान प्रधान गुरु गुहरूप चित्तानन्द नाथ स्वरूप प्रकाशेण ज्ञान प्रधान गुरु गुहरूप चित्तानन्द नाथ स्वरूप प्रकाशेन आनन्देश्वरेण संरक्षितोऽहं नित्यानन्द रूपोऽस्मि ब्रह्म आनन्द रूपोऽस्मि। अवयव त्रयाति तेन नित्येन अवस्था त्रय साक्षिण अधिशोधेन भव पञ्च कोशौयति ऋग्देन बोधेन शिव सच्चिदानन्द रूपेण मुक्तेन श्रवण मनन निधिध्यासन समाधि निष्ठा परोक्षाणु भव स्वमात्रावशेषित प्रकाशमान महेश्वरेण आनन्देश्वरेण संरक्षितोऽहं नित्यानन्द रूपो।